ं श्रीदशरथकृतशनिस्तोत्रं ज्ञात्वा सरस्वतीं देवीं गणाध्यक्षं सुपूजितं राजा दशरथस्तोत्रं सौरे हृदमदाकरोत् नमः कृष्णाय नीलाय सिखिखण्डनिभाय च नमो नीलमधुकाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्रुतिजटाय च नमो विशालनेत्राय शुष्कोदरभयानका नमः पौरुषगात्राय स्थूलरोमाय ते नमः नमो नित्यं क्षुदाताय नित्यतृप्ताय ते नमः नमो गोराय रौद्राय भीषणाय करालिने नमो दीर्घाय शुष्काय कालदंश्रनमोऽस्तु ते नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्ते भास्करे भयदायिने अधो दृष्टे नमस्ते स्तु संवर्तकनमोऽस्तु ते नमो मन्दगते तुभ्यं निष्प्रभाय नमो नमः तपसा ज्ञानदेहाय नित्ययोगरताय च ज्ञानचक्षुर्नमस्तेऽस्तु कस्य पात्मजसूनवे तुष्टो ददासि राज्यं त्वं क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरो रगा त्वयावलोकी तासौरे दैन्यमासु व्रजन्ति ते ब्रह्मा यमश्चैव मुनयः सप्ततारका राज्यभ्रष्टा पतन्ति तव दृष्ट्यावलोकिता च नाशं यान्ति समूलता प्रसादं कुरु मे सौरे प्रणत्वाहि त्वमद्धिता शनिः उवाच प्रीतोऽस्मि तव राजेन्द्रस्तोत्रेणानेन सम्प्रति अदेयं वा परं तुभ्यं प्रीतोऽहं प्रददामि ते त्वया कृतं तुमत्स्तोत्रं यः पठेदिह मानव एककालं द्विकालं वा पीडां मुञ्चामि तस्य वै